नेति गणना लघु चेतसाम् उदार चरितानां तु विगता वर्णैव धीः सततं साधुवृत्तिम् अङ्गीकुर्वाणाः सुन्दरगिरः वार्तावलीदर्शकाः वार्तावल्याः अभिनवम् अङ्कम् आदाय पुनः एकदा उपस्थितः वयं भवतां समेषाम् आमोदनाय। ज्योतिः अहं समर्पयामि सादरम् अभिवादनाञ्जलिम्। गुणैश्वर्य मंडिताः संस्कृत सेवारताः प्रियदर्शकाः ऋचाहम् अपि प्रस्तौमि प्रणतिसुमं भवद्भ्यः धृत धैर्येभ्यः सर्वेभ्यः प्रिय प्रेक्षकेभ्यः। ऋचे अस्माकं भारतीय दर्शनेषु प्रतिपादितमस्ति यत् एतस्मिन् अनित्ये चराचरे सर्वं प्रियातिप्रियमपि दुःखानुस्यूतं भवति इति। सत्यम्। अतः अनंत सुखाभिलाषिकैः विद्वद्भिः निर्लिप्तैः सम्भूय विधेयानि स्वीय कर्तव्यानि। अस्माकं च अद्यतनं सुभाषितमपि एतमेव सद्भावं बोधयति अत्र। परिग्रहो हि दुःखाय यद् यत् प्रियतमं नृणाम् अनन्त सुखमाप्नोति तद् विद्वान् यस्त्वकिञ्चनः। अच्छी लगने वाली वस्तुओं का परिग्रह ही मनुष्यों के लिए दुखदायक होता है और जो अकिंचन है, स्वतः से निर्लिप्त है, वह विद्वान ही अनंत सुख पाता है। The root cause of sorrow is the quest to possess articles of desire. However, one who is egoless and free from selfishness, that wise person only gets eternal happiness. सर्वथा उत्प्रेरकं सुभाषितम् अपरिग्रहानुपूर्वकं जीवनं खलु सर्वथा प्रशंसार्हम्। ऋचे परिग्रहः अपि कर्तव्यः एव सकल सप्ताहस्य देश विदेशगतं वृत्तान्तजातं प्रस्तोतुम्। नूनं तर्हि साप्ताहिकं देश विदेशगतं घटनाजातं सर्वं संक्षिप्य अस्माभिः प्रस्तूयते अत्र प्रवाहि वार्ता माध्यमेन। प्रधानमंत्री नरेंद्र मोदी श्री स्वामी नारायण मंदिर द्वारा आयोजितं युवा शिविर इत्येतं सम्बोधितवान्। सः उक्तवान् यत् देशः शृङ्खलाबद्धं वितरणं समेत्य प्रत्येकस्मिन् क्षेत्रे द्रुतगत्या एधमानः अस्ति। प्रधानमन्त्री उक्तवान् यत् प्रवर्तमानसमये भारतं जगतः तृतीयं सर्वाधिकं विशालतमं स्टार्टअप इकोसिस्टम् इति अस्ति। एतस्य नेतृत्वम् अस्माकं युवानः एव कुर्वन्तः सन्ति। राष्ट्रपतिः रामनाथ कोविन्दः कैरेबिया देशद्वयस्य यात्रायाः द्वितीये चरणे सेंट विन्सेंट एंड ग्रेनेडाइन्स इत्येतस्य विशेष संसत्सत्रं सम्बोधितवान्। राष्ट्रपतिः उक्तवान् यत् द्वयोः देशयोः मध्ये ऐतिहासिकः सम्बन्धः अस्ति। अत्र अवसरे देशद्वयमन्तरा सन्धिज्ञापनपत्रेषु हस्ताक्षराणि जातानि। अन्ताराष्ट्रिय योग दिवसम् उपलक्ष्य सवेगं सज्जताः विधीयमानाः सन्ति। एतस्यामेव श्रृङ्खलायां रक्षामन्त्रालयेन योगोत्सवः आयोजितः। दिल्लीस्थे छावनी परिसरे रक्षामन्त्रिणा रक्षाराज्यमन्त्रिणा च समं सेनायाः अनेके अधिकारिणः योगस्य विभिन्नाः क्रियाः कृतवन्तः। लोकसभाध्यक्ष ओम बिर्लाः IFTDO इत्येतस्य 49तमं सम्मेलनं नवदिल्ल्याः विज्ञानभवने उद्घाटितवान्। अत्र लोकसभाध्यक्ष उक्तवान् यत् सम्पूर्णे विश्वे आगामि समये मानव संसाधनं प्रभावयुतम् उत्पादकं च कर्तुम् IFTDO इत्येतस्य अनन्यं महत्त्वम् अस्ति। शंघाई सहयोग संघटनम् उत्तरप्रदेशस्य काशीनगरीं देशानां सांस्कृतिक पर्यटन राजधानी रूपेण घोषितवत्। शंघाई सहयोग संघटनम् 8 देशानां संघटनमस्ति यत्र भारत, चीन, रूस, पाकिस्तान, उज्बेकिस्तान, कजाकिस्तान, ताजिकिस्तान, किर्गिस्तान देशानां समावेशः अस्ति। देशस्य पृथक् पृथक् भागाः अधुना प्रकृतिपीडिताः सन्ति। देशस्य उत्तरवर्ति भागाः यत्र उष्णप्रकोपाक्रान्ताः सन्ति, अपरत्र असम, कर्णाटक, केरल राज्येषु जलविप्लवेन जनजीवनं पर्याकुलितम् अस्ति। कान चलचित्र महोत्सवे कंट्री ऑफ ऑनर इत्येतत् भारतीय मण्डपस्य उद्घाटनं केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः कृतवान्। अत्रावसरे सः ऐषमः 53तमस्य भारतीय अन्ताराष्ट्रिय चलचित्र महोत्सवस्य विज्ञापनपत्रमपि विमोचितवान्। अत्रान्तरे भारते वैदेशिक चलचित्राणां निर्माणाय, छायाङ्कनाय च $60,200 मुद्रायाः क्षमतापूर्वकं 30% धनराशि प्रदानपरक सहायता प्रोत्साहनपरक योजनायाः घोषणा विहिता।
G7 देशानां समूहेन यूक्रेन देशाय वित्तीय सहायता प्रदानम् उद्दिश्य सहमतिः अभिव्यक्ता। तत्रैव संयुक्तराज्यामेरिकीय संसदः सीनेट् इत्याख्येन उच्चसदनेन यूक्रेन देशाय सैन्यार्थिक मानवीय सहायताम् अवलम्ब्य $40 मुद्रायाः सहायता अनुमोदिता। दिल्ल्यां देवर्षि नारद पत्रकार सम्मान समारोहः आयोजितः। अत्र देशस्य 12 पत्रकारेभ्यः विभिन्न श्रेण्याः अन्तर्गतं पुरस्काराः प्रदत्ताः। एतस्मिन् समारोहे मुख्यातिथिरूपेण केन्द्रीयः मत्स्यपालन पशुपालन दुग्धोत्पादन राज्यमन्त्री डॉ संजीव कुमार बालियानः उपस्थितः आसीत्। अमृतवाणी एषा संस्कृत भाषा पुरातन कालात् भारतीयैः तत्त्वचिन्तकैः नित्यम् आसेविता। ऐ भोः, संस्कृतामृतम् एतत् पातुं नित्यं प्रयतन्ते वैदेशिकाः अपि। सत्यमभिहितं त्वया। यथा हि फ्रांस देशीयाः लोकाः भारतस्य संस्कृतिं भाषां च प्रति गहनाभिरुचिं सन्दधते। प्रियदर्शकाः, फ्रांस देशीयम् एतत् संस्कृत प्रेम अधिकृत्य वृत्तमेकं प्रस्तुमः अत्र वार्तावल्याम्। फ्रांस देशः विश्वस्मिन्नपि विश्वे सर्वजनानां कृते अस्ति आकर्षणभूतः सर्वथा राष्ट्रविशेषः। तत्र हि भारतात् सुदूरे फ्रांस देशे दृश्यते भारतीय संस्कृति समाराधन विवर्धन परौ दंपती संस्कृत शास्त्र संरक्षण निमग्नौ विशेषौ। I am born in a Sanskrit library. Here are a number of books which were my father's library, and I have added some more, many more. So I have always heard my father speaking about Sanskrit and countries of the Far East. My father-in-law, Jean Filiosa, he was not only a Sanskrit scholar, also a Tamil scholar. He was a very great Indologist and renowned Indologist all over the world. स्वपितुः अर्थात् डॉक्टर ज़ां फिलियोजा इत्येतस्मात् संस्कृत दीक्षां प्राप्य एव फ्रांस देशीयेन वैयाकरणेन डॉक्टर पियर सिल्वन फिलियोजा वर्येण साम्प्रतं यावत् संस्कृत व्याकरण शास्त्रस्य फ्रेंच भाषायाम् अनेकान् ग्रन्थान् प्रकाश्य संस्कृत भाषायाः कृतः अस्ति महान् प्रसारः। The Patanjali's Mahabhashya, a great work in Vyakarana, the greatest work in Vyakarana of around the Christian beginning or just 2 centuries before Christ. This is a very difficult text, but a very beautiful one, and I was very enthusiastic to learn and to study this book. I have translated some parts in French, and I have always been insisting that the beautiful Sanskrit is a Sanskrit which is understood with a good knowledge of Panini's Ashtadhyayi. Here French people are very much interested to know about Indian culture through Sanskrit texts or other Indian languages also. But Sanskrit is more interesting for them because they have heard so much about Sanskrit. So, and especially those who study yoga and Ayurveda, these people are much interested in knowing Sanskrit because they know when they study yoga, they refer to this Bhagavad Gita. डॉक्टर पियर सिल्वन फिलियोजा वर्यः तस्य भार्या च वसुन्धरा अनुदिनं फ्रांस देशीयान् संस्कृतं प्रति उत्साहयितुं स्तः कटिबद्धौ। निश्चयेन समेषां कृते एतौ भारत भारती सुगन्ध प्रसारकौ प्रेरणास्रोतौ भूतौ। वार्तावल्यै सुनीलः जोशी। ज्ञानोपासनायाः एषा एव सनातनी परंपरा कालानुरूप परिष्कार पुरस्सरम् अव्याहतम् अनुपाल्यते संस्कृतामृत पिपासुभिः। सत्यम,
एवं विधा एव संस्कृतामृत पिपासुः प्रथितयशाः देशे विदेशेषु च भारतीय संस्कृति संस्कृत संरक्षकः शास्त्रदक्षः हि विद्वान् वार्तावली सौभाग्यवशात् उपस्थितः अस्ति अद्य तृतीयातिथि रूपेण। तेन सह एव साधितं तृतीया प्रभागान्तर्गतं संस्कृतमयं संवाद विशेषं पश्यामः तावत्। संस्कृत जगति स्वनामधन्यं शास्त्रानुभविनं साम्प्रतं दिल्ली विश्वविद्यालये नवनियुक्तं संस्कृत विभागाध्यक्षम् आचार्यं प्रोफेसर ओमनाथ विमिली वर्यम् अहम् अभिवादये। प्रणामाः महोदय, वार्तावल्याः साक्षात्कार सरण्याम् अहं भवतः स्वागतं करोमि। अनेन आमन्त्रणेन आत्मानं बहु संस्कृतं विभावयामि। साधुवादानां शतं शतम्, अभिवादनानां शतं शतम्। प्रथमं तावत् प्रष्टुमिहे यत् भवतां संस्कृतशिक्षणारम्भः कथं जातः? भवद्भिः कुत्र संस्कृतशास्त्राणि अधिगतानि? मम मातृपितृपादानां वैदिकधर्मं प्रति सनातनसंस्कृतिं प्रति निष्ठा वा भवतु, तेषां प्राचीनभारतीय आर्षबोधं प्रति अभिरुचिर्वा भवतु, निष्ठा वा भवतु, मामकमेव किमपि सौभाग्यजातं वा भवतु, यस्मात् कस्मादपि कारणात् 12 वर्षदेशीयो अहं संस्कृतशास्त्राणि वैशिष्ट्येन अध्येतुं तैः तदानीन्तने मूर्धन्ये बहु विश्रुतकीर्तिनि विद्यासंस्थानके आर्ष गुरुकुल यज्ञतीर्थ एटाख्ये अहं सम्प्रेषितः। तत्र पंडितप्रवराणाम् आचार्य विश्वदेव प्रभृतीनां गुरूणां पादपद्मयोः उपविश्य सामान्यतः संस्कृतवाचो अभ्यासस्य विशेषतश्च त्रिमुनि व्याकरणशास्त्रश्रवणस्य महदेव किञ्चित् सौभाग्यजातं मया तत्र आसादितं। तदनु अत्र दिल्ली विश्वविद्यालये स्नातकोत्तरपरीक्षा विद्यावारिधिपरीक्षा च मया उत्तीर्णा। तदनु सर्वमपि आत्मीयम् अध्ययनं मया इतः एव सम्पादितम्। महोदय, भवता दक्षिण कोरिया देशस्य एकस्मिन् विश्वविद्यालये अध्यापितं। तर्हि वयं ज्ञातुमिच्छामः यत् भवतः तत्रत्य अनुभवः कः? तत्रत्य संस्कृताध्ययनस्य स्थितिः का अस्ति? मया तत्र वसता संस्कृतभाषया सह पातञ्जलं योगदर्शनमपि अध्यापितं, गौतमीयं न्यायदर्शनमपि अध्यापितं, काणादं वैशेषिकदर्शनमपि अध्यापितं। वयं जानीमः बौद्धधर्मं दर्शनं च प्रायशः सर्वे एव कोरियावासिनः समुपासते। यद्यपि वर्तमानकालिककोरियादेशे ख्रैष्टधर्मावलम्बिनां जनसङ्ख्या अपि भूयसी वर्तते। तत्र कस्मिंश्चिदपि सम्प्रदायविशेषे अविश्वसतां वर्गोऽपि महान् कश्चन वर्तते। पुनरपि सामान्यतया सामूहिकं कोरियाई चैतन्यं बौद्धधर्मदर्शनयोः चेष्टया संचेष्टितं वर्तते, संचेष्टितं तिष्ठति। अत एव कारणात् मन्ये कोरियावासिनां साधारण्येनापि भारतीयबोधं प्रति, संस्कृतं प्रति, संस्कृतिं प्रति यत्किमपि भारतीयं वर्तते तत्सर्वं प्रति तत्र उत्साहः वर्तते। ते तस्मिन् तेषु विषयेषु ते श्रद्धानाः प्राप्यन्ते, ते समुत्साहमानाः प्राप्यन्ते। कामम् अत्रत्या वयं भारतीयाः एव आत्मीयं यत् किञ्चिदपि वर्तते तत्सर्वं पुरस्कृत्य सहमाना एव भवामः। कोरियादेशे केषुचित् विश्वविद्यालयेषु संस्कृतस्य प्रारम्भिकम् अध्ययनम् अध्यापनं च भवति। तत्र विविधेषु विश्वविद्यालयेषु भारतीयदर्शनस्य विभागाः वर्तन्ते, भारतीयदर्शनम् अध्याप्यते। तत्र संस्कृतं स्वभावतः भवत्येव किञ्चित्। तत्र भारतीयराजदूतावासेपि संस्कृत अध्ययन अध्यापनस्य काचन व्यवस्था कदाचन क्रियमाणा भवति। कोरियाई वासिनः सोत्साहं तत्र भागं गृह्णन्ति। महोदय, वेद, दर्शन, काव्यशास्त्र, साहित्य
भाषाविज्ञानादिविषयेषु प्राचीनग्रन्थेषु भवान् पारङ्गतः अस्ति। लौकिकदृष्ट्या एतेषां प्रासङ्गिकतां कथं निरूपयति भवान्? वस्तुतः एतेषु सर्वेषु शास्त्रेषु प्रत्येकं शास्त्रम् एतावत् सुविततं वर्तते यत् एकस्यापि समग्र अध्ययनाय तत्र काचित् गतिः स्यात् इत्येतदर्थमपि नैकानि जन्मानि अपेक्षन्ते। तत्र सकलेषु अपि शास्त्रेषु पारङ्गतेः मादृशानां का कथा, कुतः प्रश्नः? वस्तुतः एतेषु शास्त्रेषु यः सन्देशः वर्तते स तथा विपुलः वर्तते, तथा व्याप्तिमान् वर्तते, तथा अकालकः वर्तते यत् एतेषां शास्त्राणाम् अल्पीयसो अल्पीयानपि अंशः मानवस्य जीवनं धन्यं कर्तुम् अलमस्ति। स्वल्पमप्यस्य धर्म्यस्य त्रायते महतो भयात् इति भगवान् गीतासु भाष्यते, वयं जानीमः। अकालकानाम् एतेषां शास्त्राणां सार्वकालिकप्रासङ्गिकत्वं प्रसज्यते, किमुत आधुनिकप्रासङ्गिकत्वमेव सर्वेषु अपि कालेषु एतेषां शास्त्राणां प्रासङ्गिकता सुतरां प्रसज्यते। महोदय, सद्य एव भवान् दिल्ली विश्वविद्यालये संस्कृतविभागस्य विभागाध्यक्षदायित्वं स्वीकृतवान्। विभागाध्यक्षरूपेण तत्र विभागोन्नत्यै विशिष्टतां नवीनतां वा आनेतुं भवतः सज्जताः काः सन्ति? वयं जानीमो यदा आङ्ग्लाः अत्र शासनं कुर्वाणाः बभूवुः तदा संस्कृतभाषया अपि सह तेषां सम्पर्कः सञ्जातः। संस्कृतनिबद्धग्रन्थैः सह अपि तेषां सम्पर्कः सञ्जातः। शास्त्रैः सह अपि तेषां सम्पर्कः सञ्जातः। तेषाम् अनेन सम्पर्केण सार्धं तेषाम् अनुसन्धानप्रविधिरपि संस्कृतजगत् प्राविशत्। वयम् अनुभवामः अयं प्रवेशः संस्कृत अध्ययनस्य नवीनाः गुणवतीः काश्चन दिशः समाकारयामास। एतद्युगीनं संस्कृताध्ययनं वयं 3 कल्पेषु विभज्य द्रष्टुं शक्नुमः। वयं पश्यामः यत् संस्कृताध्ययनस्य प्रथमे कल्पे संस्कृतविद्वांसः, संस्कृत अनुसन्धातारः संस्कृतग्रन्थानाम् अन्वेषणकर्मसु, सम्पादनकर्मसु, अनुवादकर्मसु च व्यापृताः आसन्। अयं संस्कृत अध्ययन अध्यापन शोधकर्म दिक्षु कश्चन महान् पादन्यासः आसीत्। तदनुवर्तिनि द्वितीये कल्पे तेषां ग्रन्थानां तत्र विमर्शः उपस्थापितः संस्कृतविद्वद्भिः, संस्कृतम् अनुसृत्य अनुसन्धानं कुर्वद्भिः। एतस्य अनुसन्धानस्य कारणात् विविधानां ग्रन्थानां विविधानाम् आलेखानां प्रकाशनं जातम्। एतस्मिन् प्रकाशे विषयविशदनस्य नूतना विधयः प्रववृतिरे। अस्यां प्रवृत्तौ वयं तुलनात्मकतायाः, समालोचनात्मकतायाः, विश्लेषणात्मकतायाश्च गुणान् पश्यामः। संस्कृताध्ययनस्य तृतीयः कल्पः अधुना प्रवर्तमानः वर्तते। वयं संस्कृतस्य अध्यापकाः, वयं संस्कृतस्य छात्राः अस्य तृतीयस्य कल्पस्य साक्षिणो वर्तामहे। वयं जानीमः प्रत्येकं शास्त्रस्य अनेके मूलग्रन्थाः तत् विषयप्रतिपादकाः वर्तन्ते। तेषु ग्रन्थेषु अगणिताः टीकाग्रन्थाः वर्तन्ते। तेषु टीकाग्रन्थेषु न केवलं मूलग्रन्थानाम् आशयविशेषा एव विशदीकृताः वर्तन्ते, परं विविधैः संवादैः, विविधैः विसंवादैः ते ग्रन्थाः तेषां मूलग्रन्थानाम् आशयाः विशदीकृताः, समर्थिताः वर्तन्ते। साम्प्रतम् आधुनिकैः संस्कृतछात्रैः तत्र विषयेषु शोधकर्मनिरतैः ते विषयाः, ते आशयाः विशदनीयाः। अयं तेषां कृते नूतनः अवसरः वर्तते। अन्ते संस्कृतछात्रेभ्यः शोधार्थिभ्यश्च भवान् किं सन्देशं प्रदातुम् इच्छति? विश्वविद्यालयीयेषु संस्कृतछात्रेषु
मूलग्रन्थानां तत्रत्य टीकाग्रन्थानां वा अध्ययनस्य प्रवृत्तेः अभावः परिलक्ष्यते। प्राध्यापकाः अपि तान् एतदर्थं न प्रवर्तयन्ति, न प्रेरयन्ति। अहं तु दृढं विश्वसिमि यत् छात्राः तेषां ग्रन्थानाम् अध्ययनकर्मणि प्रवृत्ताः भवेयुः, प्रवृत्तिमन्तो भवेयुः। अध्यापकाः तत्र तत्र प्रेरयितारो भवेयुः। अयं विश्वविद्यालय संस्कृतविभागस्य विभागानां गुरुकुलीकरणस्य समयः। अयं तेषां विद्यापीठीकरणस्य समयः। आधुनिक शोध विधि प्रविधिस्तु अनुसरणीयः एव, अनुपालनीयः एव, अनुवर्धनीयः एव। यूनः संस्कृतछात्रान् सम्बोधयितुकामः अहं वदामि, संस्कृतम् अस्माकम् अस्मिता अस्ति, भविष्यच्च अस्मितावतामेव भवति। अहं जानामि भवन्तः अस्मितावन्तः, भवन्तः भविष्यद्वन्तः। महोदय, भवता अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थं भूरिशः धन्यवादः। नमो नमः। साधुवादाः। मङ्गलं भवतु भवताम्। शोभनं प्रियदर्शकाः, संवादैः सह एव वार्तावल्याः गीतानुवादस्पर्धा तु सुतरां लोकप्रियताम् आवहति। अपि स्मर्यते भवद्भिः आस्माकीनं स्पर्धागीतम्? सजन रे झूठ मत बोलो, खुदा के पास जाना है, न हाथी है न घोड़ा है, वहाँ पैदल ही जाना है। सजन रे झूठ मत बोलो, खुदा के पास जाना है, न हाथी है न घोड़ा है, वहाँ पैदल ही जाना है। सजन रे झूठ मत बोलो। सुहृद दर्शकाः, एतस्य गीतस्य गीतानुकूलाः मौलिकानुवादाः एतस्य मासस्य 23 दिनाङ्कं यावत् अत्र वार्तावल्यै प्रेषणीयाः। ततः अग्रिमायां वार्तावली प्रस्तुत्यां स्पर्धा विजेत्री निर्णयः करिष्यते। सम्प्रति भवद्भिः दर्शकैः साकं संवादसाधकः एषः अङ्कः तु अर्धहोरावसानवेलाम् आसन्नः अस्ति। अनिच्छद्भिः अपि अस्माभिः सर्वैः कालमर्यादा नहि अतिक्राम्या। एतदर्थं तु रविचन्द्राभ्याम् एव महान् आदर्शः उपस्थाप्यते। अतः तौ एव रविचन्द्रौ भवदीय जीवनेषु तेजः मार्दवं च आविष्कुर्वताम् इति शुभम् अभिलषमाणाः वयं पुनः मिलामः नवाङ्क प्रस्तुत्या समम् इति उद्घोषयन्तः पुरस्कुर्मः अस्मदीयं पुनः नमः। सादरं समीहताम् वन्दना विधीयताम् श्रद्धया स्वमातृभूसमर्चना विधीयताम् आपदो भवन्तु वा विद्युतो लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु वा धीरता न हीयताम् वीरता विधीयताम् निर्भयेन चेतसा पदं पुरो निधीयताम् सादरं समीहताम् वन्दना विधीयताम् श्रद्धया स्वमातृभूसमर्चना विधीयताम् Thank you.